दक्षो विरिञ्चतनयोतमनोस्तनूजां लब्ध्वा प्रसूतिमिह 16 चापकन्याः। धर्मे 13 ददौ पितृषु स्वदां च स्वाहां हविर्भुजि सतीं गिरिशे त्वदंशे। मूर्तिर्हि धर्मगृहिणी सुषुवे भवन्तं नारायणं नरसकं महितानुभावं। यज्जन्मनि प्रमुदिताः कृततूर्यघोषाः पुष्पोत्करान् प्रववृषुर्नुनुवुः सुरौघाः। दैत्यं सहस्रकवचं कवचैः परीतं साहस्रवत्सरतपःसमराभिलव्यैः। पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककङ्कटममुं न्यहतां सलीलम्। अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममद्यवात्सीः। शक्रोदते शमतपो बलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघायमारं। कामो वसन्तमलयानिलबन्धुशाली कान्ताकटाक्षविशिखैर्विकसद्विलासैः। विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयात जगदे मृदुहासभाजा। भीत्यालमङ्गजवसन्तसुराङ्गनावो मन्मानसं त्विह जुषध्वमिति ब्रुवाणः। त्वं विस्मयेन परितः स्तुवतामतैषां प्रादर्शय स्वपरिचारककातराक्षीः। सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः। दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं तां। दृष्टोर्वशीं तव कथां च निशम्य चक्रः पर्याकुलो जनिभवन्महिमावमर्शात्। एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णधनुस्त्वमेव। दक्षस्तु धातुरतिलालनयारजोन्दो नात्यादृतस्त्वयि च कष्टमशान्तिरासीत्। येन व्यरुन्दसभवत्तनुमेव सर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत्। क्रुद्धेशमर्दितमकर्षतु कृत्तशीर्षो देवप्रसादितः रामतलब्धजीवः। तल्पूरितः क्रतुवरः पुनरापशान्तिं सत्त्वं प्रशान्तिकरपाहि मरुत्पुरेश। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। आनन्दचिन्मयने शरणं। श्रीचोट्टानिक्कर भगवती अम्मये शरणं। नारायण अखिलगुरो भगवन् नमस्ते।